ओम श्री महागणपति श्री महात्रिपुर सुंदरी संवादा अग्नि अमृत रुद्र प्रसाद सिद्ध्यर्थे सर्ववांछा सिद्ध्यर्थे च वांछा कल्पलता मंत्र जपम अहम करिष्ये। विनियोगः। ओम अस्य श्री वांछा कल्पलताख मनो नाना सूक्त समूह मंत्रस्य आनंद भैरव गणका अंगिरस कश्यप वशिष्ठ विश्वामित्र संवर्तन ऋष्य देवी गायत्री त्रिष्टुभ अनुष्टुभ छंदासी श्री महात्रिपुर सुंदरी महागणपति संवादः अग्निः अमृत रुद्रो देवता श्रीं बीजम ह्रीं शक्ति क्लीं कीलकम श्री महात्रिपुर सुंदरी रुद्र प्रसाद पूर्वकम निखिल वांछायाः भावना अस्य सकल मनोरथ सिद्ध्यर्थे जपे विनियोगः। ओम ऐं अथ कल्पलताम ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम यद्दत् कच्च पितरं घाभिसुरजास्रभं ते हिते वसेहे ओम गं क्षिप्रसादनाय गंगं बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम गं क्षिप्रसादनाय गंगां प्रति बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात्। ओम गं क्षिप्रसादनाय गंगां ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम जातवेद से सुन्वां सोम रायति निदधाति वेदः साना प्रकृति दुर्गानि विश्वानावे सिंधु दूताग्निः। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम समानो मन समिति समानि समाना मनः सत्यमेकां समानं मंत्रभिः मंत्रेव समानेन वो विखाजुहोमि। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम संभिद्वीपसे वित्रनगरे विश्वानर्जा आइलस्पदेशां विध्यसे सा नो भुसुन्याभरः। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम समानो मन समिति समानि समाना मनः सच्चित्तमेकां समानं मंत्रभिः मंत्रेव समानेन भो विखाजुहोमि। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम जातवेद से सुनवाम सोम रायति निदधाति वेदा साना प्रकृति दुर्गानि विश्वानावे सिंधु दूताग्निः। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात्। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम यद्दत् कच्च पितरं घाभिसुरजास्रभं तनिते वसेहे। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गों गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम गणानां त्वा गणपति गहवामहे कवि कवीनामुपसर्वस्तं ज्येष्ठराजं ब्राह्मणानां ब्राह्मणस्पदाना श्रीरीतिभिः साधनम्। ओम गं क्षिप्रसादनाय गंगं ते बरबरदां ह्रीं क्रों सर्वजनं मे वस्मानै स्वाहा। सोम क्लीं ऐं ओम भूभद्रं नो अपि वातै मनः। ओम ऐं श्रीं ह्रीं क्लीं जूं सः बं ठं अमृतरुद्राय आं ह्रीं क्रों प्रतिकूलं मे वत्सत अनुकूलं मे वसमाने वसमाने स्वाहा। दमयन्तीं लाभ्यां तु नमस्कारं करोम्यहम् अविवादो भवेदत्र कलिदोष प्रशान्त्येः एकमत्यं भवेदेषां ब्राह्मणानां पृथक् धियां निवेदतां च जाय संवादाग्नेः प्रसीद मे ओम मह इति प्रथम पर्यायः। ओम ऐं श्रीं ह्रीं लां क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौम ओम दत्त कच्च विसुर्जा सर्वं ते वसेः। ओम गं क्षिप्रसादनाय गंगं ते प्रवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम गं क्षिप्रसादनाय गंगं ते प्रवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात्। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम जात वेद से सुनवां सोमरायति निदधाति वेद सन प्रकृति दुर्गानि विश्वानावे सिन्धुदूताग्निः। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम समानो मन समिति समानी समाना मनः सच्चित्त मेखां समानं मंत्र वै मंत्रे समानेन भो अभिकाजोहमि। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम सं गच्छध्वं सं वदध्वं सं वो मनांसि जानतां देवा भागं यथा पूर्वे संजनानाम् उपास्ते। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम समानो मन समिति समानी समाना मना सच्चित्त मेखां समानं मंत्रे भी मंत्रे व समानेन भो अभिकाजोमि। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम जात वेद से सुनवां सोम रायति निदधाति वेदः स न प्रकृति दुर्गानि विश्वानावे सिन्धुदूताग्निः। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात्। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम विद्यत् कच्च वितनुद्घा विसुर्जा सर्वं ते वसेः। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम अग्ने मन्युः प्रतिनूदनं परेखां दद्धो गोपा परिपाहि नस्तन्नमः प्रत्यञ्चो यन्तु नियुक्तं पुनन्ते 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 मेघां चित्तं प्रबोधां विनेखतों गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम भुवः मर्तामोत्से स्वाहा। ओम शांति शांति शांति। ओम ऐं श्रीं ह्रीं क्लीं जूं सः बं ठं अमृतरुद्राय आं ह्रीं क्रों प्रतिकूलं मे वश्यत अनुकूलं मे वस्वाने वस्वाने स्वाहा। दमयन्तीं लाभ्यां तु नमस्कारं करोम्यहम् अविवादो भवेदत्र कलिदोष प्रशान्ति एकमत्तं भवेदेषां ब्राह्मणानां पृथक् धियां निवेदतां च जाय संवादाग्नेः प्रसीद मेः इति द्वितीयपर्यायः। ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम विद्यत् कच्च वितनुद्घा विसुर्जा सर्वं ते वसेः। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्वां गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम गं क्षिप्रसादनाय गंगं ते वरवरदां ह्रीं क्रों सर्वजनं मे वस्वाने स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात् ॐ गं क्षे प्रसादनाय गङ्गं ते प्रवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ जात वेशे सुन्वां सोम रायति निदधाति वेदसा न प्रकृति दुर्गानि विश्वानाभे सिन्धुदूताग्निः ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं हसकल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ समानो मन समिति समानि समानं मनः सच्चित्तमेखां समानं मन्त्रेभिमन्त्रे वा समानेन वो विखाजोमि ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ समानो मन समिति समानि समानं मनः सच्चित्तमेखां समानं मन्त्रेभिमन्त्रे वा समानेन विकाजुहोमि ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ समानो मन समिति समानि समानं मनः सच्चित्तमेखां समानं मन्त्रेभिमन्त्रे वा समानेन वो विकाजुहोमि ॐ गं क्षे प्रसादनाय गङ्गां ते प्रवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ जातवेदसे सुन्वां सोम रायति निदधाति वेदसा न प्रकृति दुर्गानि विश्वानाभे सिन्धुदूताग्निः ॐ गं क्षे प्रसादनाय गङ्गां ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात् ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं दत्त कच्च पितरनुघा विसुरजा सर्वं तयि ते वसे हे ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ यो मामग्ने भाग्नं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भाग्नं कुरु स्वाहा ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ स्वाहा इन्द्रो विश्वसराजतिः ॐ ऐं श्रीं ह्रीं क्लीं जुं सः बं ठं अमृत रुद्राय आं ह्रीं क्रों प्रतिकूलं मे वसतु अनुकूलं मे भस्मानै स्वाहा दमयन्तीं लाभ्यां तु नमस्कारं करोम्यहम् अविवादो भवेत् अत्र कलिदोष प्रशान्ते एकमत्यं भवेदेषां ब्राह्मणानां पृथक् धियां निवेर्तां च जाय संवादाग्नेः प्रसीद मे इति तृतीयपर्यायः। ॐ ऐं श्रीं ह्रीं लं क्लीं ग्लौं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं दत्त कच्च पितरनुघा विसृजा स्रवं ते ते वसे हे ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात् ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ जातवेदसे सुन्वां सोम रायति निदधाति वेदसा न प्रकृते दुर्गानि विश्वानाभे सिन्धुदूताग्निः ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ समानो मन समिति समानि समाना मनः सच्चित्तमेखां समानं मन्त्रभिमन्त्रे वा समानेन वो अभिकाजुहोमि ॐ गं क्षे प्रसादनाय गङ्गं ते वरवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा सौं क्लीं ऐं ॐ ऐं श्रीं ह्रीं लं क्लीं गं गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सौं ॐ समानि वा आकुति समाना हृदयानि वे समानमस्तु वो मनो यथा वसुसाहसतिः ॐ गं क्षे प्रसादनाय गङ्गं ते बरबरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम समानो मत समिति समानि समाना मना सचित मेखां समाना मंत्रेभ्य मंत्रेभ्य समानेन भो विखाजो ओम ओम गम क्षिप्र साधनाय गंगम ते बरबरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लां क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम जात वेद से सुनवाम सोमरायति निधाति वेदासन प्रकृति दुर्गानि विश्वाना वेद सिंधु दूताग्नि ओम गम क्षिप्र साधनाय गंगम ते प्रवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम त्र्यंबकं जयामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मोक्षीमामृतात् ओम गम क्षिप्र साधनाय गंगम ते प्रवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम गम क्षिप्र साधनाय गंगम ते प्रवरदां ह्रीं क्रों सर्वजनं भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम इद्यत् कच्छ वितरण घा विसृजा स्रवं तैते वसे हे ओम गम क्षिप्र साधनाय गंगम ते प्रवरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम ऐं श्रीं ह्रीं लं क्लीं ग्लों गम गगल ह्रीं श्रीं कैल ह्रीं सकल ह्रीं ऐं क्लीं सोम अजेस्माध्यासनाय चाभूमानागशोभयं जाग्रत् स्वप्न संकल्पो पापोऽयं दुष्मन्तं संवृक्षन्तु यो न दुष्टितं वृक्षन्तु ओम गम क्षिप्र साधनाय गंगम ते बरबरदां ह्रीं क्रों सर्वजनं मे भस्मानै स्वाहा। सोम क्लीं ऐं ओम भूर्भुवः स्वः सन्नो अस्तु द्विपदे सं चतुष्पदे ओम ऐं श्रीं ह्रीं क्लीं जूं स बं ठं अमृतोद्राय आं ह्रीं क्रों प्रतिकूलं मे वश्यत अनुकूलं मे भस्मानै भस्मानै स्वाहा। दमयन्तीलाभ्यां तु नमस्कारं करोम्यहम् अविवादो भवेत् तत्र कलिदोष प्रशान्त्ये एकमत्यं भवेदेषां ब्राह्मणानां पृथग् धियां निवर्तां च जाय संवादाग्नेः प्रसीद मे इति चतुर्थ पर्यायः। ओम गुहाति गुगुप्ता त्वं गृहास्मि कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् परमेश्वरी।